रुद्रगीता। श्रीरुद्र उवाच। जितं त आत्मविद्वर्या स्वस्तये स्वस्तिरस्तु मे। भवता राधसाराद्धं सर्वस्मा आत्मने नमः। नमः पङ्कजनाभाय भूतसूक्ष्मेन्द्रियात्मने। वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे। सङ्कर्षणाय सूक्ष्माय दुरन्तायान्तकाय च। नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने। नमो नमो अनिरुद्धाय हृषीकेशेन्द्रियात्मने। नमः परमहंसाय पूर्णाय निभृतात्मने। स्वर्गापवर्गद्वाराय नित्यं शुचिषडे नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे। नम ऊर्ज इषेत्रय्याः पतये यज्ञरेतसे। तृप्तिदाय च जीवानां नमः सर्वरसात्मने। सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे। नमः त्रैलोक्यपालाय सह ओजबलाय च। अर्थलिङ्गाय नभसे नमोऽन्तर्बहिरात्मने। नमः पुण्याय लोकाय अमुष्मै भूरिवर्चसे। प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे। नमो धर्मविपाकाय मृत्यवे दुःखदाय च। नमस्त आशिषामीशा मनवे कारणात्मने। नमो धर्माय बृहते कृष्णाय कुण्ठमेधसे। पुरुषाय पुराणाय साङ्ख्ययोगेश्वराय च। शक्तित्रयसमेताय मीढुषेऽहङ्कृतात्मने। चेत आकूतिरूपाय नमो वाचो विभूतये। दर्शनं नोदिदृक्षूणां देहि भागवतार्चितं। रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं। स्निग्धप्रावृद्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं। चार्वायतचतुर्बाहु सुजातरुचिराननं। पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं। सुद्विजं सुकपोलास्यं समकर्णविभूषणं। प्रीतिप्रहसितापाङ्गम् अलकैरूपशोभितं। लसत्पङ्कजकिञ्जल्कादुकूलं मृष्टकुण्डलं। स्फुरत्किरीटवलयाहारनूपुरमेखलं। शङ्खचक्रगदापद्मामालामण्युत्तमर्धिमत्। सिंहस्कन्धद्विषो बिभ्रत् सौभगग्रीवकौस्तुभम्। श्रियानपायिन्या क्षिप्ता निकषास्मोरसोल्लसत्। पूररेचकसंविघ्ना वलिवल्गुदलोदरं। प्रतिसङ्क्रामयद्विश्वं नाभ्यावर्तगभीरया। श्यामश्रोण्यधिरोचिष्णु दुकूलस्वर्णमेखलं। समचार्वाङ्घ्रिजङ्घोरु निम्नगानसुदर्शनम्। पदाशरत्पद्मपलाशरोचिषा नखद्युभिर्नोऽन्तरघं विधुन्वता। प्रदर्शय स्वीयमपास्तसाध्वसं पदं गुरो मार्गगुरुर्तमोजुषाम्। एतद्रूपमनुध्येयम् आत्मशुद्धिमभीप्सतां। यद्भक्तियोगो भयदः स्वधर्ममनुतिष्ठताम्। भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनाम्। स्वाराज्यस्याप्यभिमता एकान्तेनात्मविद्गतिः। तं दुराराध्यमाराध्या सताम् अपि दुरापय। एकान्तभक्त्या को वाञ्छेत् पादमूलं विना बहिः। यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते। विश्वं विध्वंसयन् वीर्या शौर्यविस्फूर्जितभ्रुवा। क्षणार्धेनापि तुलये न स्वर्गं न पुनर्भवं। भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः। अथानगाङ्घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिस्नानविधूतपाप्मनां। भूतेष्वनुक्रोशसुसत्त्वशीलनां स्यात्सङ्गमोऽनुग्रह एष नस्तव। न यस्य चित्तं बहिरर्थविभ्रमं। तमो गुहायां च विशुद्धमाविशत्। यद्भक्तियोगान् गृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिम्। यत्रेदं यजते विश्वं विश्वस्मिन् अवभाति यत् तत्त्वं ब्रह्म परं ज्योतिर्आकाशम् इव विस्तृतम्। यो माययेदं पुरुरूपया सृजद् बिभर्ति भूयः क्षपयत्यविक्रियः। यद्भेदबुद्धिः सैवात्मदुःस्थया त्वमात्मतन्त्रं भगवन् प्रतीमहि। क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः साधु यजन्ति सिद्धये। भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च तयेव कोविदाः। त्वमेक आद्यः पुरुषः सुप्तशक्तिः तयार्जः सत्त्वतमो विभिद्यते। महानहं खं मरुदग्निवार्धराः सुरर्षयो भूतगणा इदं यतः। सृष्टं स्वशक्त्येदमनुप्रविष्टश्चतुर्विधं पुरमात्मांशकेन। अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते हृषीकैर्मधुसारगम्यः। स एष लोकान् अतिचण्डवेगो विकर्षसिस्त्वं खलु कालयानः। भूतानि भूतैरनुमेयतत्त्वो घनावलीर्वायुरिवाविशह्यः। प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसम्। त्वमप्रमत्तः सहसाभिपद्यसे क्षुल्लेलिहानो हिरिवाघुमन्तकः। कस्त्वं पदाब्जं विजहाति पण्डितो यस्तेवमानाव्ययमानकेतनः। विशङ्कयास्मद्गुरुरर्चति स्म यद्विनोपपत्तिं मनवश्चतुर्दश। अतत्त्वमसि नो ब्रह्मन् परमात्मन् विपश्चिताम्। विश्वं रुद्रभयध्वस्तम् अकुतश्चिद्भयागतिः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे।